भगवान् सूर्यस्तोत्रमहामन्त्रस्य अगस्त्य ऋषिः अनुष्टुप् छन्दः श्रीसूर्यनारायणो देवता सूं बीजं ह्रीं शक्तिः यं कीलकं सूर्यप्रसादसिद्ध्यर्थे जपे विनियोगः। आदित्याय अङ्गुष्ठाभ्यां नमः। अर्काय तर्जनीभ्यां नमः। दिवाकराय मध्यमाभ्यां नमः। प्रभाकराय अनामिकाभ्यां नमः। सहस्रकिरणाय कनिष्ठकाभ्यां नमः। मार्ताण्डाय करतलकरपृष्ठाभ्यां नमः। आदित्याय हृदयाय नमः। अर्काय शिरसे स्वाहा। दिवाकराय शिखायै वषट्। प्रभाकराय कवचाय हुं। सहस्रकिरणाय नेत्राय वौषट्। मार्ताण्डाय अस्त्राय फट्। भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम् ध्यायेत् सूर्यमनन्तशक्तिकिरणं तेजोमयं भास्वरं भक्तानामभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम् आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिं भक्ताभीष्टवरप्रदं दिनमणिं मार्ताण्डमाद्यं शुभम्। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः पञ्चब्रह्मामयाकारा येन जाता नमामितम्। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुख जन्म मृत्यु जरा व्याधि संसार भयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः अस्तकाले स्वयं विष्णुः त्रयीमूर्तिर्दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। पद्महस्तः परं ज्योतिः परेशाय नमो नमः। अण्डयोने कर्मसाक्षिणादित्याय नमो नमः। कमलासन देवेश कर्मसाक्षिन् नमो नमः। धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादिव्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतच्छिव प्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। इति सूर्यस्तोत्रं सूर्यस्तोत्रप्रारम्भः। अस्य श्रीभगवान् सूर्यस्तोत्रमहामन्त्रस्य अगस्त्य ऋषिः अनुष्टुप् छन्दः श्रीसूर्यनारायणो देवता सूं बीजं ह्रीं शक्तिः यं कीलकं सूर्यप्रसादसिद्ध्यर्थे जपे विनियोगः। आदित्याय अङ्गुष्ठाभ्यां नमः। अर्काय तर्जनीभ्यां नमः। दिवाकराय मध्यमाभ्यां नमः। प्रभाकराय अनामिकाभ्यां नमः। करपृष्ठाभ्यां नमः। आदित्याय हृदयाय नमः। अर्काय शिरसे स्वाहा। दिवाकराय शिखायै वषट्। प्रभाकराय कवचाय हुं। सहस्रकिरणाय नेत्राय वौषट्। मार्ताण्डाय अस्त्राय फट्। भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम् ध्यायेत् सूर्यमनन्तशक्तिकिरणं तेजोमयं भास्वरं भक्तानामभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम् आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिं भक्ताभीष्टवरप्रदं दिनमणिं मार्ताण्डमाद्यं शुभम्। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः पञ्चब्रह्मामयाकारा येन जाता नमामितम्। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुख जन्म मृत्यु जरा व्याधि संसार भयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः अस्तकाले स्वयं विष्णुः त्रयीमूर्तिर्दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। पद्महस्तः परं ज्योतिः परेशाय नमो नमः। अण्डयोने कर्मसाक्षिणादित्याय नमो नमः। कमलासन देवेश कर्मसाक्षिन् नमो नमः। धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादिव्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतच्छिव प्रोक्तं सर्वसिद्धिकरं परं। सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। इति सूर्यस्तोत्रं सूर्यस्तोत्रप्रारम्भः। अस्य श्रीभगवान् सूर्यस्तोत्रमहामन्त्रस्य अगस्त्यऋषिः, अनुष्टुप् छन्दः, श्रीसूर्यनारायणो देवता, सूं बीजं, ह्रीं शक्तिः, यं कीलकं, सूर्यप्रसादसिद्ध्यर्थे जपे विनियोगः। आदित्याय अङ्गुष्ठाभ्यां नमः। अर्काय तर्जनीभ्यां नमः। दिवाकराय मध्यमाभ्यां नमः। प्रभाकराय अनामिकाभ्यां नमः। सहस्रकिरणाय कनिष्ठकाभ्यां नमः। मार्ताण्डाय करतलकरपृष्ठाभ्यां नमः। आदित्याय हृदयाय नमः। अर्काय शिरसे स्वाहा। दिवाकराय शिखायै वषट्। प्रभाकराय कवचाय हुं। सहस्रकिरणाय नेत्राय वौषट्। मार्ताण्डाय अस्त्राय फट्। भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम् ध्यायेत् सूर्यमनन्तशक्तिकिरणं तेजोमयं भास्वरं भक्तानामभयप्रदं। भक्तानामभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम्। आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिं भक्ताभीष्टवरप्रदं दिनमणिं मार्ताण्डमाद्यं शुभम्। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः पञ्चब्रह्मा मयाकारा येन जाता नमामि तं। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुख जन्म मृत्यु जरा व्याधि संसार भयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः अस्तकाले स्वयं विष्णुः त्रयीमूर्तिर्दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। पद्महस्तः परं ज्योतिः परेशाय नमो नमः। अण्डयोने कर्मसाक्षिन्नादित्याय नमो नमः। कमलासन देवेश कर्मसाक्षिन्नमो नमः। धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादिव्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतत् शिवप्रोक्तं सर्वसिद्धिकरं परं। सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। इति सूर्यस्तोत्रं सूर्यस्तोत्रप्रारम्भः। अस्य श्रीभगवान् सूर्यस्तोत्रमहामन्त्रस्य अगस्त्य ऋषिः, अनुष्टुप् छन्दः, श्रीसूर्यनारायणो देवता, सूं बीजं, ह्रीं शक्तिः, यं कीलकं, सूर्यप्रसादसिद्ध्यर्थे जपे विनियोगः। आदित्याय अङ्गुष्ठाभ्यां नमः। अर्काय तर्जनीभ्यां नमः। दिवाकराय मध्यमाभ्यां नमः। प्रभाकराय अनामिकाभ्यां नमः। सहस्रकिरणाय कनिष्ठकाभ्यां नमः। मार्ताण्डाय करतलकरपृष्ठाभ्यां नमः। आदित्याय हृदयाय नमः। अर्काय शिरसे स्वाहा। दिवाकराय शिखायै वषट्। प्रभाकराय कवचाय हुं। सहस्रकिरणाय नेत्राय वौषट्। मार्ताण्डाय अस्त्राय फट्। भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम् ध्यायेत् सूर्यमनन्तशक्तिकिरणं तेजोमयं भास्वरं भक्तानामभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम्। आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिं भक्ताभीष्टवरप्रदं दिनमणिं मार्ताण्डमाद्यं शुभम्। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः पञ्चब्रह्मा मयाकारा येन जाता नमामि तं। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुख जन्म मृत्यु जरा व्याधि। संसारभयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः। अस्तकाले स्वयं विष्णुः त्रयीमूर्तिर्दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः। सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। पद्महस्तः परं ज्योतिः परेशाय नमो नमः। अण्डयोने कर्मसाक्षिन्नादित्याय नमो नमः। कमलासन देवेश कर्मसाक्षिन्नमो नमः। धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादिव्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतत् शिवप्रोक्तं सर्वसिद्धिकरं परं। सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। इति सूर्यस्तोत्रं सूर्यस्तोत्रप्रारम्भः। अस्य श्रीभगवान् सूर्यस्तोत्रमहामन्त्रस्य अगस्त्यऋषिः, अनुष्टुप् छन्दः, श्रीसूर्यनारायणो देवता, सूं बीजं, ह्रीं शक्तिः, यं कीलकं, सूर्यप्रसादसिद्ध्यर्थे जपे विनियोगः। आदित्याय अङ्गुष्ठाभ्यां नमः। अर्काय तर्जनीभ्यां नमः। दिवाकराय मध्यमाभ्यां नमः। प्रभाकराय नामिकाभ्यां नमः। सहस्रकिरणाय कनिष्ठकाभ्यां नमः। मार्ताण्डाय करतलकरपृष्ठाभ्यां नमः। आदित्याय हृदयाय नमः। अर्काय शिरसे स्वाहा। दिवाकराय शिखायै वषट्। प्रभाकराय कवचाय हुं। सहस्रकिरणाय नेत्राय वौषट्। मार्ताण्डाय अस्त्राय फट्। भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम् ध्यायेत् सूर्यमनन्तशक्तिकिरणं तेजोमयं भास्वरं भक्तानामभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम्। आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिं भक्ताभीष्टवरप्रदं दिनमणिं मार्ताण्डमाद्यं शुभम्। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः। पञ्चब्रह्मामयाकारा येन जाता नमामितं। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुख। जन्म मृत्युजरा व्याधि संसारभयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः। अस्तकाले स्वयं विष्णुः त्रयीमूर्तिर्दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः। सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। पद्महस्तः परं ज्योतिः परेशाय नमो नमः। अण्डयोने कर्मसाक्षिन्नादित्याय नमो नमः। कमलासन देवेश। नमो नमः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादिव्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतत् शिवप्रोक्तं सर्वसिद्धिकरं परं। सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। इति सूर्यस्तोत्रं सूर्यस्तोत्रप्रारम्भः। अस्य श्रीभगवान् सूर्यस्तोत्रमहामन्त्रस्य अगस्त्यऋषिः, अनुष्टुप् छन्दः, श्रीसूर्यनारायणो देवता, सूं बीजं, ह्रीं शक्तिः, यं कीलकं, सूर्यप्रसादसिद्ध्यर्थे जपे विनियोगः। आदित्याय अङ्गुष्ठाभ्यां नमः। अर्काय तर्जनीभ्यां नमः। दिवाकराय मध्यमाभ्यां नमः। प्रभाकराय अनामिकाभ्यां नमः। सहस्रकिरणाय कनिष्ठकाभ्यां नमः। मार्ताण्डाय करतलकरपृष्ठाभ्यां नमः। आदित्याय हृदयाय नमः। अर्काय शिरसे स्वाहा। दिवाकराय शिखायै वषट्। प्रभाकराय कवचाय हुं। सहस्रकिरणाय नेत्राय वौषट्। मार्ताण्डाय अस्त्राय फट्। भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम् ध्यायेत् सूर्यमनन्तशक्तिकिरणं तेजोमयं भास्वरं भक्तानामभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम्। आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिं भक्ताभीष्टवरप्रदं दिनमणिं मार्ताण्डमाद्यं शुभम्। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः। पञ्चब्रह्मामयाकारा येन जाता नमामितम्। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुख। जन्म मृत्युजरा व्याधि संसार भयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः। अस्तकाले स्वयं विष्णुः त्रयीमूर्तिर्दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः। सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। पद्महस्तः परं ज्योतिः परेशाय नमो नमः। अण्डयोने कर्मसाक्षिणादित्याय नमो नमः। कमलासन देवेश कर्मसाक्षिन्नमो नमः। धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादिव्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतत् शिवप्रोक्तं सर्वसिद्धिकरं परं। सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। इति सूर्यस्तोत्रं सूर्यस्तोत्रमहामन्त्रस्य अगस्त्यऋषिः, अनुष्टुप् छन्दः, श्रीसूर्यनारायणो देवता, सों बीजं, ह्रीं। यं कीलकं, सूर्यप्रसादसिद्ध्यर्थे जपे विनियोगः। आदित्याय अङ्गुष्ठाभ्यां नमः। अर्काय तर्जनीभ्यां नमः। दिवाकराय मध्यमाभ्यां नमः। प्रभाकराय अनामिकाभ्यां नमः। सहस्रकिरणाय कनिष्ठकाभ्यां नमः। मार्ताण्डाय करतलकरपृष्ठाभ्यां नमः। आदित्याय हृदयाय नमः। अर्काय शिरसे स्वाहा। दिवाकराय शिखायै वषट्। प्रभाकराय कवचाय हुं। सहस्रकिरणाय नेत्राय वौषट्। मार्ताण्डाय अस्त्राय फट्। भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम्। ध्यायेत् सूर्यमनन्तशक्तिकिरणं तेजोमयं भास्वरम्, भक्तानामभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम्, आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिं, भक्ताभीष्टवरप्रदं दिनमणिं मार्ताण्डमाद्यं शुभम्। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः, पञ्चब्रह्मा मयाकारा येन जाता नमामितम्। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः, जन्म मृत्यु जरा व्याधि संसार भयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः, अस्तकाले स्वयं विष्णुः त्रयीमूर्तिर्दिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः, सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। पद्महस्तः परं ज्योतिः परेशाय नमो नमः। अण्डयोने कर्मसाक्षिणादित्याय नमो नमः। कमलासन देवेश कर्मसाक्षिन् नमो नमः। धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादिव्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं, स्तोत्रमेतत् शिवप्रोक्तं सर्वसिद्धिकरं परम्। सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। इति सूर्यस्तोत्रं